तत्त्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तं आदित्यवर्णं तमसः परस्तात् तमे विदित्वा तिरुक्सुमेति नान्यः पन्था विद्यते यदाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्योनिं परिपश्यन्ति धीरा तस्मिन् हतस्थुर्भुवनानि विश्वा यो देवेभ्यः आदिपतियो देवानां पुरोहिता पूर्वो यो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मण जनयन्तो देवा अग्रे तदब्रों यस्त्वैवं ब्राह्मणो विद्यास्तस्य देवाः सन्वसे शीर्षते लक्ष्मी पत्न्या अहोरात्रे पार्श्वे हरिः ओम आशोषिषानो ब्रह्मो न भीमो घना घनाचो वणचर्षणीनां संक्रन्दने निविषये कवीराः सदग्वं सेना अध्यत् साकमिन्द्रः संक्रन्दनेना निविषेण जिष्णुना युत्कारेण दृष्टवनेन दृष्णुना तदिन्द्रेण जय तत्तत्संधं वयुधो नर युगहस्तेन विष्णुना शयुगहस्तैः सनिखङ्गिभिर्शिष्यग्वं सृष्टा सयुध इन्द्रयो